सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां। नमस्करोमि। सर्वेषां कृते संस्कृतदिनस्य शुभाशयाः। श्रावणमासस्य पूर्णिमातिथिं संस्कृतदिनरूपेण आचरामः बहुभ्यः वर्षेभ्यः। वस्तुतः 1969 भारते एषा परम्परा प्रचलति। तदानीं श्रीमती इंदिरा गांधी महोदया प्रधानमन्त्रिस्थानम् अलङ्करोति स्म। MC छगळ महोदयः मानवसंसाधन विभागस्य सचिवः आसीत्, मन्त्री आसीत्। पुनः कदाचित् अटल बिहारी वाजपेयी महोदयस्य शासनकाले संस्कृतवर्षम् इति 2000तमं वर्षम् आचरितं। तदा एव संस्कृतसप्ताहस्य कल्पना आगता। एवं कालान्तरे विश्वसंस्कृतदिवसः इति श्रावणपूर्णिमायाः उद्घोषणं जातं। तन्नाम अधुना विश्वे सर्वत्र श्रावणपूर्णिमा इति यत् दिनमस्ति तत् दिनं संस्कृतदिनत्वेन वयं सर्वेपि आचरामः। मित्राणि, एकां कथां वदामि। प्राचीनकाले वाराणसी नगरे एकः संस्कृतपण्डितः आसीत्। तस्य नाम नागेशभट्टः। महान् पण्डितः आसीत्। संस्कृतग्रन्थानां संस्कृतशास्त्राणां व्याख्यानं रचयति स्म सः। एवं कदाचित् एकस्य ग्रन्थस्य व्याख्यानं करोति स्म। तदा दिल्ली नगरे राजा आसीत् शाहजहान्। एतस्य संस्कृतपण्डितस्य विषये शाहजहान् सर्वं कार्यं शृणोति। एतादृशः एकः पण्डितः काशीनगरे वसति। सः संस्कृतार्थं सम्पूर्णं जीवनमेव समर्पितवान्। अतः तस्य कृते किञ्चित् साहाय्यम् अहं करोमि इति भावनया शाहजहान् किं कृतवान्? स्वभृत्यं वाराणसीं प्रेषितवान्। किमर्थं? तं पण्डितं दिल्लीनगरम् आनयतु इति सूचयित्वा। भृत्यः वाराणसीनगरम् आगतवान्। नागेशभट्टस्य पर्णकुटीरम् आगतवान्। निवेदितवान्, हे पण्डित, भवन्तं दिल्लीनरेशः शाहजहान् चक्रवर्ती आह्वयति। भवतः कृते यत् यत् सौकर्यम् आवश्यकं, साहाय्यम् आवश्यकं तत्सर्वमपि प्रददातुं सः सिद्धः। गृहम् आवश्यकं चेत् गृहं सः ददाति, धनम् आवश्यकं चेत् धनं ददाति। भृत्याः सेवकाः आवश्यकाः चेत् सेवकान् ददाति। कृपया आगच्छतु। नागेशभट्टः हसन् उक्तवान्, हे सहोदर, मम कृते किमपि नावश्यकम्। अहं तं द्रष्टुमपि न इच्छामि। यदि कदाचित् सः मां द्रष्टुम् इच्छति तर्हि सः वाराणसीम् आगच्छेत्। कृपया गच्छतु इति। भृत्यः ततः दिल्ली नगरं प्राप्तवान्। शाहजहान् महाराजम् एवं सूचितवान्, महाराज, सः नागेशभट्टः एवमेव सूचितवान्, यदि आवश्यकं तर्हि भवान् तत्र गच्छेत् इति तस्य सूचना। अतः अहं किं करोमि? तदा विना कोपं विना क्रोधं शाहजहान् वाराणसीं प्रति स्वयमेव प्रस्थितवान्।
वाराणसीनगरे नागेशभट्टस्य आश्रमं सः प्राप्तवान्। भो नागेशभट्ट, अहमस्मि दिल्लीनरेशः शाहजहान्। भवतः साहाय्यार्थं किमपि आवश्यकं चेत् मां सूचयतु, सर्वं किमपि अहं दातुं सक्षमः अस्मि। नागेशभट्टः हसन्नेव महाराजमुक्तवान्, महाराज, भवान् तु महाराजः, प्रजानां क्षेमं भवतः दायित्वं, क्षेमः द्रष्टव्यः, अतः भवान् तत् प्रष्टुं शक्नोति, अर्हति। किन्तु मम कृते किमपि साहाय्यं न आवश्यकं, यतोहि मम जीवितं सम्पूर्णम् एतस्यै संस्कृतसेवायै समर्पितं, ग्रन्थव्याख्यानाय समर्पितं, शास्त्रव्याख्यानाय समर्पितम्, अतः कृपया भवान् गच्छतु। किन्तु शाहजहान् ततः न प्रतिगच्छति। पुनरपि सः अपेक्षां करोति, हे पण्डित, किमपि साहाय्यं मत्तः भवान् स्वीकरोतु। अन्ते अन्यगतिः नासीत्। नागेशभट्टः उक्तवान्, हे महाराज, तर्हि एकं साहाय्यं भवान् कर्तुं शक्नोति। किं साहाय्यम्? अहं भूमौ उपविश्य शास्त्रलेखनं कुर्वन्नस्मि, ग्रन्थव्याख्यानं कुर्वन्नस्मि। मम पृष्ठभागे कश्चित् दुर्मांसः अस्ति। दुर्मांसः इति मलयाळभाषायां कून् दुर्मांसः अस्ति। तस्य दुर्मांसस्य भारेण, कारणेन, वेदनया, पीडया अहम् अधिककालं यावत् लेखनं कर्तुं न शक्नोमि। अतः तं दुर्मांसं स्थापयितुं, प्रवेशयितुम् एतस्यां भित्तौ एकं द्वारं निर्मातु। यदि भवान् शक्नोति तत् किञ्चित् कृत्वा गच्छतु इति। महाराजस्य अद्भुतं जातं। महाराजः स्वयमेव उपस्थितः चेदपि स्वस्मै, स्वस्य कृते अधिकं किमपि सः न इष्टवान्, न प्रार्थितवान्। संस्कृतपण्डितानां जीवनं कियत् अद्भुतकरम्, आदर्शकरम् इति शाहजहान् चिन्तयति। सः तं नमस्कृत्य ततः गच्छति। मित्राणि, भारते ये संस्कृतपण्डिताः जीवितवन्तः आसन्, तेषां सर्वेषां जीवनं संस्कृताय समर्पितमासीत्। स्वस्मै स्वल्पं समाजाय सर्वस्वम् इति सर्वे चिन्तयन्ति स्म, भावयन्ति स्म। संस्कृतं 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 संस्कृतम् इति एकमेव लक्ष्यं तेषां जीवने आसीत्। सुभाषितानाम् उपदेशद्वारा, श्लोकानाम् उपदेशद्वारा, कथानाम् उपदेशद्वारा ते समाजं पोषितवन्तः। मित्राणि, संस्कृतदिनस्य अस्मिन् शुभे मुहूर्ते अस्माकमपि दायित्वं, संस्कृतशिक्षकाणाम् अस्माकम् अपि धर्मः, स एव धर्मः, तदेव दायित्वं। समाजाय उत्तमं कार्यं वयं दद्मः, समाजे उत्तमं कार्यं कुर्मः, संस्कृतद्वारा समाजस्य पोषणं वयं कुर्मः। अहं संस्कृतं पठितवान्, अहं संस्कृतं जानामि, मम जीवनम् इव, मम पठनमिव, मम ज्ञानमिव अन्येषामपि ज्ञानं भवेत्, अन्येषामपि जीवनं भवेत्। मम कालानन्तरं प्रलयः इति एकोपि संस्कृतशिक्षकः न चिन्तयेत्। मम कालानन्तरम् एका दीर्घा परम्परा, ज्ञानपरम्परा, कर्मिणां परम्परा, धीराणां परम्परा, संस्कृतनिष्ठानां परम्परा, तादृशीम् एकां परम्परां निर्माय एव अहम् इहलोकात् निर्गच्छामि इति एकं लक्ष्यम् अस्माभिः सर्वैः अपि स्वीकरणीयं। तदा एव संस्कृतशिक्षकस्य मम जीवनं सार्थकं भवति। मित्राणि, समाजे संस्कृतार्थं कार्यं कुर्वन्ति सङ्घटनानि बहूनि सन्ति, बहूनि सङ्घटनानि। किन्तु सर्वाण्यपि सङ्घटनानि एकत्र लिखित्वा अथवा तेषां पट्टिकां कृत्वा एकवारं यदा वयं निरीक्षामहे तदा अवगन्तुं शक्नुमः, तानि सङ्घटनानि प्रायशः सर्वाण्यपि कागदमात्रनिष्ठानि एव। संस्कृतक्षेत्रे प्रत्यक्षं कार्यं कर्तुं केपि अग्रे नागच्छन्ति। ते स्वकीयं कार्यं साधयन्तः अग्रे अग्रे गच्छन्ति। अतः संस्कृतशिक्षकरूपेण, संस्कृतशिक्षकेण मया अस्माभिः च
संस्कृतार्थं बहु किमपि कार्यं करणीयमस्ति, साधनीयमस्ति। प्रतिदिनमिव संस्कृतस्य एकं नूतनं श्लोकम् अहं पठामि इति एकं ध्येयं वयं स्वीकुर्मः। तस्यैव नाम स्वाध्यायः। डिग्री सम्पादनाय बहूनि पुस्तकानि मया पठितानि। बिरुदप्राप्त्यै बहूनि कार्याणि अहं ज्ञातवान्। किन्तु यदा बिरुदस्य प्रमाणपत्रं हस्ते प्राप्तं तदा आरभ्य पुनः पुस्तकस्य उद्घाटनं मया कदापि न कृतम्। एवं न, प्रतिदिनम् एकं नूतनं ज्ञानं मया प्राप्तव्यं, प्रतिदिनं कश्चित् नूतनः सन्देशः मया प्राप्तव्यः। एतत् एकं ध्येयम् अस्माकं भवेत्। स्वाध्यायः, कालिदासस्य काव्यानाम् अध्ययनं, सुभाषितसङ्ग्रहात् एकैकस्य सुभाषितस्य अध्ययनं, एकं श्लोकं यदा अहं प्राप्नोमि तदा तस्य श्लोकस्य अन्वयकरणं कथमिति ज्ञानम्, अर्थविचिन्तनं कथमिति ज्ञानं, तत्रत्याः व्याकरणांशाः के इति तत् तस्य विषयस्य ज्ञानम्, एवं बहुविधं ज्ञानं मया प्राप्तव्यम्। अधुना मया किं चिन्तनीयं, मम वयः 43 वयसि, अस्मिन् वयसि एतावत् पर्यन्तं मया किं किं पठितं, ततोपि अधिकं बहु किमपि मया अग्रिमवर्षाभ्यन्तरे पठनीयम्। एवम् एकस्मात् संस्कृतदिनात् अग्रिमवर्षस्य संस्कृतदिनपर्यन्तं यः कालः अस्ति तस्मिन् कालखण्डे पुनरपि बहून् ग्रन्थान् अहं पठामि, परिशीलयामि, प्रचारयामि, शास्त्रतत्त्वं समाजे वितरामि। एतदेकं ध्येयं मया स्वीकरणीयं। मित्राणि, गतदिने यदा फेस्बुक् मध्ये पश्यामि स्म, एकं लेखनमहं दृष्टवान्। भविष्यपुराणस्य विषये कश्चित् सहोदरः, अनुजः, वयसा अपि अनुजः, ज्ञानेनापि अनुजः, सः किमपि लिखितवान्। भविष्यपुराणे महामदः इति एकः प्रयोगः अस्ति। महामदः इति प्रयोगः मुहम्मद विषये अस्ति इति कश्चित् लिखितवान्। अतः हिन्दूनां शास्त्रग्रन्थे, भविष्यपुराणे, पुराणग्रन्थे मुहम्मदस्य चर्चा अस्ति इति उक्त्वा सः किमपि लिखन्नासीत्। अतः अस्माकं शास्त्रं वक्रीकर्तुं, संस्कृतग्रन्थान् वक्रीकर्तुं प्रयतमानाः जनाः बहवः सन्ति। तेषां निवारणं यदि करणीयं, तेषाम् अवरोधः यदि करणीयः, रोधनं करणीयं, तर्हि अस्माभिः संस्कृतज्ञैः संस्कृतं यथाविधि पठनीयं भवति, ज्ञानार्जनं करणीयं भवति। एकैकस्य विषयस्य, एकैकस्य बिन्दोः, एकैकस्य शास्त्रस्य न्यूनातिन्यूनं तस्य आहत्य किञ्चित् स्वरूपं मया ज्ञातव्यं भवति। मित्राणि, संस्कृतदिने अस्मिन् एवमेव किञ्चित् संस्कृतनिष्ठं चिन्तनं सर्वैः अपि अस्माभिः क्रियते चेत् एषा संस्कृतमाता अचिरादेव विश्वगुरुस्थानं प्राप्स्यति। तत्र मम संशयः नास्ति। यदा अहं संस्कृतं पठितुम् आरब्धवान् तदा संस्कृतस्य भारतीयं चित्रं मम मनसि अस्ति। इदानीं 40 अधिकानि वर्षाणि अतीतानि, तस्य 4 गुणितं 5 गुणितं 6 गुणितं चित्रं परिवर्तितं। संस्कृतस्य विशालं क्षेत्रं निर्मितम् अद्य। विशिष्य देशीयविद्याभ्यासपद्धतौ अपि संस्कृताय विशिष्टं स्थानं कल्पितम् इति श्रूयते। मित्राणि, अग्रिमः कालः संस्कृतस्य कालः, संस्कृतभाषायाः नवोदयस्य कालः। तस्मिन् काले यदा सर्वेपि जनाः संस्कृतं पठन्ति तदा ते सर्वेपि संशयदूरीकरणार्थं कस्य समीपम् आगच्छेयुः? मादृशानां समीपं, भवादृशानां समीपं, संस्कृतशिक्षकाणां समीपं। तदा तेषां संशयानां दूरीकरणाय अस्माकम् अन्या गतिः न स्यात्। पुस्तकानि द्रष्टव्यानि भवन्ति। तादृशम् एकं वातावरणम् अग्रे आगम्यमानम् अस्ति इति प्रतिजानीमः। तदर्थम् अधुनैव सज्जाः भवेमः। तत्र संशयः कदापि कोऽपि संशयः नास्ति। नित्यं निरन्तरं सदा सर्वदा किमपि संस्कृतपुस्तकं, संस्कृतग्रन्थं पठामः, ज्ञानस्य वर्धनं कुर्मः। श्रावणपूर्णिमायाः अस्मिन् शुभे मुहूर्ते एतावदेव उक्त्वा विरमामि। एषः सन्देशः सर्वेभ्यः प्रेषणीयः। यदि भवान् इच्छति एतं सन्देशं, यदि एतानि संस्कृतवाक्यानि भवतः रोचकानि अभवन् तर्हि कृपया प्रसार्यताम् एषः सन्देशः। नमस्करोमि सर्वान्। पुनरेकवारं नमस्ते।